सर्वेभ्यो नमो नमः भारतम् भारतम् स्वच्छ भारतमिदम् निर्मलम् सुन्दरम् पूर्ण भारतमिदम् भारतम् भारतम् स्वच्छ भारतमिदम् निर्मलम् सुन्दरम् पूर्ण भारतमिदम् बालकाय मार्जितम् बालाभिभूषितम् मातृभिर्ललितम् पितृभिर्पालितम् निर्भरोऽस्मि सदा वर्धितोऽस्मि सदा स्वच्छराष्ट्रोपरि याश्रितोऽस्मि सदा मुक्तदूषण भवेत् च प्रदूषण भवेत् भारतम् मे सदा मुक्तमातम् भवेत् प्रतीयोऽस्म्यहम् स्वच्छ भारत भवेत् निश्चयोऽपि कृतम् स्वच्छ राष्ट्रम् भवेत् नगरी केवलम् मार्गेऽपि सर्वदा वस्तूनि यत्र तत्र न क्षिप्तानि स्युः इह रेल् मेट्रोपास्यानेऽपि सर्वदा मलमुक्तम् भवेत् स्वच्छयुक्तम् सदा श्रीयुतम् सुस्थिरम् सुकृतम् सोभितम् भारतम् विश्वे भूयात् ओर्जस्वितम् सर्वे देशे सुसिद्धम् प्रसिद्धम् च स्यात् भारतम् हर्निशम् सुश्रुतम् विस्मृतम् रिक्तरोगम् च क्लेशम् च दुःखम् भवेत् पूर्ण भारतमिदम् रिक्तशोकम् भवेत् सुख समृद्धि च सर्वत्र नित्यमुदे भारतम् भूतले स्वच्छतां भवेत् न त्रयोः शृङ्खलो दण्डता स्यात् क्वचित् न च बाला भवेत् भीतयोः क्वचित् सक्रियम् सत्यपथ चालकाय रक्षितम् निर्भयम् निर्मलीमस्पवित्रम् इदम् स्वच्छ सङ्कल्पनाय स्वराष्ट्रमिदम् स्वच्छ मनसा वयम् स्वच्छताम् प्राप्नुमः स्वच्छ मनसा वयम् स्वच्छताम् प्राप्नुमः स्वच्छ मनसा वयम् स्वच्छताम् प्राप्नुमः भारतम् भारत भारतम् भारतम् स्वच्छ भारतमिदम् निर्मलम् सुन्दरम् पूर्ण भारतमिदम् धन्यवादः।